नियतिकृत नियम रहितां लादैकमयीमनन्य परतन्त्रां नवरसरुचिरां निर्मितिम् आदधति भारती कवेर्जयति। श्लिष्ट परम्परित रूपकस्य उदाहरणं विद्वन्मानस हंस इति पद्यं वर्तते। अस्य पद्यस्य प्रथम पादः यः वर्तते तस्य अर्थः गतदिने प्रतिपादितः। द्वितीये पादे वर्तते दुर्गामार्गन नीललोहित। दुर्गामार्गन अत्र श्लेषः अस्ति। दुर्गामार्गन इति पदं श्लिष्ट पदं वर्तते। दुर्गाणाम् अमार्गणम्। मार्गणं नाम अन्वेषणम् याचनं वा। मार्गणं याचनेन्वेषे इति कोशवचनं वर्तते। तो एकः अर्थः वर्तते दुर्गाणाम् अमार्गणम् अनन्वेषणम्। अयं वर्ण्यमानः यः राजा वर्तते स कदाचिदपि युद्धात् न पलायते। अतः दुर्गानाम् आश्रयणम् अनेन न क्रियते। ये पराजिताः भीरवः भवन्ति ते पर्वतजलादि दुर्गेषु प्रच्छन्नाः भूत्वा युद्धं कुर्वते। किन्तु अयं राजा दुर्गाणां पर्वतादि दुर्गाणां अमार्गणं करोति अनन्वेषणं करोति। दुर्गं न आश्रयति। तर्हि दुर्गानाम् अमार्गणं दुर्गामार्गणम्। पुनः अन्यः वर्तते दुर्गायाः भगवत्याः मार्गणम् अन्वेषणम् याचनम्। तर्हि दुर्गायाः भगवत्याः मार्गणम् दुर्गामार्गणम्। एवं दुर्गामार्गन इति शब्दस्य द्वौ अर्थौ। दुर्गाणाम् अमार्गणम् दुर्गायाः मार्गणं च। द्वयोः अर्थयोः प्रतिपादनं दुर्गामार्गण इति एकेनैव पदेन भवति। यद्यपि द्वावपि अर्थौ भिन्नौ तथापि दुर्गामार्गण रूपैक शब्दबोध्यत्वं द्वयोः एव अर्थयोः वर्तते। तद्वशात् अत्र एक पद बोध्यत्व रूपम
धर्मम आदाय अभेदः कल्प्यते दुर्गाणां मार्गणम एव दुर्गायाः मार्गणम वर्तते। तर्हि दुर्गायाः मार्गणेन अभिन्नं यत् वर्तते दुर्गाणाम् अमार्गणम् अनन्वेषणम् तत्र अयं राजा नीललोहितः अस्ति, शिवः वर्तते। नीललोहितः शिवः दुर्गायाः भगवत्याः मार्गणं करोति। विवाहे सप्तर्षि प्रभृतिना याचनं करोति, दुर्गाम् अनुसरति, भगवतीम् अनुसरति। किंतु अयं राजा दुर्गाणां मार्गणम् अन्वेषणं स्वत्राणाय आश्रयणं वा न करोति। अतः दुर्गाणाम् अमार्गण रूपम यत् वर्तते दुर्गायाः मार्गणं तत्र नीललोहिताभिन्नः वर्णनीयः राजा वर्तते। राजनी नीललोहितस्य शिवस्य अभेदः अत्र आरोपितः भवति। तस्य आरोपस्य निमित्तं वर्तते दुर्गाणाम् अमार्गणे दुर्गायाः मार्गणस्य अभेदारोपः। पुनः अग्रे अस्ति समित स्वीकार वैश्वानर। अत्र समिध इति धकारान्तः शब्दः समित समिधौ समिधः तदा समिध शब्दस्य अर्थः काष्ठम् ईंधनम् एवं समित इति तकारान्तः यदि शब्दः तदा समित शब्दस्य अर्थः अत्र युद्धम् एवं समिध शब्दस्य समित शब्दस्य च समासे समिदिति एकरूपत्वेन एकानुपूर्वी विशिष्टत्वेन एकत्वम् अस्ति। अर्थौ द्वौ ईंधनं युद्धं च। राजा समितः अथवा समितां युद्धानां स्वीकारं करोति। राजा युद्धानां स्वीकारे कुशलः। वैश्वानरः यः भवति अग्निः। वैश्वानर शब्दः अग्निबोधकः। वैश्वानरः अग्निः समिधां
ईंधनानां काष्ठानां स्वीकारे दाह्यत्वेन स्वीकारे दहने इति भावः समर्थः वर्तते। राजा युद्धानां स्वीकारे निपुणः अस्ति। वह्निः यथा काष्ठानि दहति तथैव राजा अयं युद्धानि दहति। युद्धानां दहनं नाम युद्ध समागतानां शत्रूणां विनाशनम् अस्त्रशस्त्र ज्वालया दाहनम्। अतः यत्र समितः एव समिधः इति रूपकं भवति। समित्सु युद्धेषु काष्ठानां ईंधनानां अभेदः अत्र आरोपितः। अतः युद्धरूपं यत् वर्तते, युद्धरूपाया वर्तते समित्, तस्याः स्वीकारे यः राजा वैश्वानरः वर्तते, अग्निः वर्तते। वर्णनीये राजनि वैश्वानरस्य अभेदः आरोपितः। अत्र यदि युद्धे काष्ठाभेदस्य आरोपः क्रियते तर्हि राजनी वैश्वानरारोपः अग्न्यारोपः कर्तव्यः। अथवा राजा यदि अग्निः वर्तते वैश्वानरा भिन्नः वर्तते तर्हि राजा यं पदार्थं विनाशयति दहति तत्र वैश्वानर संबंधिनः कस्यचन काष्ठादि रूपस्य पदार्थस्य अभेदः आरोपनीयः। अत्र काव्य प्रकाशकारः पूर्वारोपं परारोपस्य हेतुं मनुते इति तस्य वाक्येन अग्रे स्फुटीभविष्यति। युद्धरूपं यत् वर्तते काष्ठं तस्य काष्ठस्य स्वीकारे एष राजा वैश्वानरः। पुनः कीदृशः अयं वर्तते तो सत्य प्रीति विधान दक्ष संबुद्धि पदम एव सर्वत्र वर्तते। अत्र सत्य प्रीति अत्र श्लेषः। सत्य प्रीति शब्दस्य द्वौ अर्थौ। एकः अर्थः वर्तते सत्ये प्रीतिः, सत्यस्य प्रीतिः, सत्य प्रीतिः। सत्य विषयकं प्रेम। राजा सत्ये प्रीतिं करोति। राजनि सत्य प्रीतिः वर्तते। तत्र सत्य प्रीतौ अयं राजा दक्षः वर्तते, कुशलः वर्तते।
इति प्रकृतः अर्थः भवति। सत्यप्रीति इति शब्दस्य अपरः वर्तते सत्याः अप्रीतिः। सत्यप्रीतिः सतीया दक्ष प्रजापतेः पुत्री तस्याः अप्रीतेः कारणम् अप्रसन्नतायाः कारणम् दक्षः एव आसीत्। दक्षः प्रजापतिः आसीत्। यतो हि स्वप्रारब्धे यागे तेन सत्याः स्वपुत्र्याः पतिः स्वकीयः जामाता शिवः अवमानितः। यतो हि ब्रह्म सभायां शिवेन स दक्षः कदाचन नादृतः आसीत्। दक्ष प्रजापतेः अधिसभं यागे शिवः न निमन्त्रितः इति पौराणिकी कथा यत्र अनुसन्धेया भवति। कदाचित् ब्रह्मणः अधिसभं शिवः पूर्वम् उपविष्टः आसीत्। दक्षः तदानीं प्रविष्टः। सर्वे दक्षस्य स्वागताय उदतिष्ठन्। शिवः नोदतिष्ठत्। तेन कुपितः दक्षः। शिवेन तु उक्तम् शिवः तस्य एव पुरः तस्य एव स्वागताय उत्तिष्ठति यस्मिन् यस्य अंतःकरणे परमात्मानं विशुद्धे अंतःकरणे वासुदेवं पश्यति। वासुदेवः हि भगवान उच्यते यतो हि सत्वं विशुद्धं वसुदेव संगीतं वर्तते। विशुद्धं अंतःकरणं वसुदेव संज्ञं भवति। तत्र यदीयते तत्र पुमान् अपावृतः। शिवेन प्रजापति पद प्राप्तिजन्य गर्वेण आवृते अंतःकरणे परमात्मा न साक्षात्कृतः। अतः तस्य स्वागते नोदतिष्ठत्। तदा प्रभृत्येव वैरं संवृत्तम्। अतः पश्चात् विधीयमाने यागे शिवः नामन्त्रितः। अतः शिवस्य अनामन्त्रणेन सती तत्र योगाग्निना स्वकीयं शरीरं ददाह। एवं सत्याः अप्रीतौ अप्रीतिः या वर्तते तत्र विधाने स निमित्तभूतः दक्षः आसीत्। एवं सत्ये प्रीतिः इति एकः अर्थः।
सत्याः अप्रीतिः इति अपरः अर्थः वर्तते। अनयोः भिन्नयोः अपि अर्थयोः सत्यप्रीति रूपैक पदबोध्यत्वम् अस्ति। अतः द्वयोः अभेदः। तर्हि सत्यप्रीतिः एव सत्ये प्रीतिः एव सत्याः अप्रीतिः। तस्याः विधाने करणे अयं राजा दक्षः दक्ष प्रजापत्यभिन्नः वर्तते। अत्र दक्षस्य अभेदारोपः कृतः वर्तते। सत्यप्रीतौ सत्याः अप्रीतेः अभेदः आरोपितः। सत्याः अप्रीत्या अभिन्नः यः वर्तते, अभिन्ना या वर्तते सत्ये प्रीतिः, तस्याः सत्यप्रीतेः विधाने अयं दक्षः अस्ति। पुनः अयं कीदृशः? तो विजय प्राग भाव भीमः भीम। विजयः अर्जुनः उच्यते। विजयः परपराभवः, शत्रुपराभवः अपि विजयः उच्यते। एवं अत्र विजयपदेन प्रकृतस्य वर्णनीयस्य राजसंबद्धस्य परपराभवस्य बोधः भवति। एवं विजय शब्द बोध्यः परपराभवः एकः अर्थः। पुनश्च विजय पदेन अर्जुनः बोध्यते। एवं विजय शब्दः नानार्थ निरूपित शक्तिकः वर्तते। विजय शब्दस्य शक्तिः अर्थद्वये निरूपिता अस्ति। एवं विजय रूपैक पदबोध्यत्वेन अर्जुन रूपस्य अर्थस्य परपराभव रूपस्य अर्थस्य च अत्र अभेदः प्रतिपादितः अस्ति। अर्थात् अर्जुना भिन्नः यः वर्तते परपराभवः, तस्य प्रागभावः। अर्जुनस्य प्रागभावः पूर्वोत्पत्तिः। तत्र पूर्वोत्पत्तौ भीमः वर्तते, भीमसेनः। राजा परपराभवस्य यः प्रागभावः भवति, पूर्वोत्पत्तिः भवति, तत्र भीम भवति, भीमः भवति, भयानकः भवति। भयजनक युद्धकारित्वेन भीमः बिभ्यति अस्मात् शत्रवः
इति भीमः भीमादयो पादाने। अत्र परपराभव रूपे उपमेये प्रकृते अर्जुनस्य अभेदः आरोपितः। यदि परपराभवः अर्जुनः वर्तते तर्हि राजा कः भविष्यति? त अर्जुनस्य ज्येष्ठ भ्राता भीमः अस्ति, तर्हि असौ राजा भीमः वर्तते। एवं अस्य पद्यस्य अर्थः अस्ति अत्र वृत्तौ प्रतिपादितं वर्तते मानसम एव मानसम। कमलायाः संकोचः एव कमलानाम् असंकोचः। दुर्गाणाम् अमार्गणम् एव दुर्गायाः मार्गणम्। समितां स्वीकारः एव वर्तते समिधां स्वीकारः। सत्ये प्रीतिः एव सत्याम् अप्रीतिः। विजयः परपराभवः एव विजयः अर्जुनः। अत्र वृत्तौ पूर्वपूर्वतनाः ये पदार्थाः ते प्रकृताः सन्ति, उपमेयभूताः सन्ति। ततः तदुत्तराः ये पदार्थाः ते उपमानभूताः सन्ति। अत्र उपमानस्य अभेदः आरोपितः वर्तते। विद्वन् मनोरूपे उपमेये मानस सरोवरस्य आरोपः। मानस सरोवर रूपस्य उपमानस्य आरोपः। कमलायाः संकोच रूपे उपमेये कमलानाम् असंकोच रूपस्य उपमानस्य आरोपः। दुर्गाणाम् अमार्गण रूपे उपमेये दुर्गायाः मार्गण रूपस्य उपमानस्य आरोपः। समितां स्वीकार रूपे अर्थात युद्ध रूपे उपमेये समिध रूपस्य काष्ठ रूपस्य उपमानस्य आरोपः। सत्य विषय प्रीति रूपे उपमेये सत्य प्रीति रूपस्य सत्याः अप्रीति रूपस्य उपमानस्य आरोपः। परपराभव रूपे उपमेये अर्जुन रूपस्य उपमानस्य आरोपः। एवं एतेषाम् उपमानानाम् एतेषु उपमेयेषु अभेदः अत्र आरोपितः अस्ति। अतः रूपकं वर्तते सामान्य लक्षणे एव प्रोक्तम् तद्रूपकमभेदो यः उपमानोपमेययोः। अत्र सर्वत्र
उपमेय पदार्थस्य उपमान पदार्थस्य च उपस्थितिः एकेनैव सृष्टेनैव शब्देन नानार्थकेन शब्देन भवति। अतः अत्र आरोपः श्लिष्ट संबंध निबंधनः वर्तते। श्लिष्ट शब्द हेतुकः वर्तते। शब्दे अत्र चमत्कारः अस्ति। श्लिष्ट शब्देन प्रतीयमानाः इमे ये आरोपाः सन्ति ते निमित्तानि सन्ति। कस्य त हंसादीनाम् आरोपाणाम्। प्रकृते राजनि हि हंसस्य सूर्यस्य शिवस्य वैश्वानरस्य दक्ष प्रजापतेः भीमसेनस्य च अभेदः आरोपितः वर्तते। यदि विद्वन्मनः मानस सरोवरः उच्यते तर्हि तत्र हंसः कः इति पुनः रूपणं कर्तव्यम्। अथवा काव्य प्रकाश पंक्ति दृशा यदि राजा हंसा भिन्नः उच्यते तदा प्रश्नः भवति हंसः तु मानस सरोवरे सुखेन तिष्ठति तर्हि राजा कुत्र तिष्ठति? तर्हि मानस सरोवरः कश्चिदपि पदार्थः कल्पनीयः। तर्हि विद्वन्मनः मानस सरोवरः उक्तः। मानस सरोवरा भिन्नः भिन्नं विद्वन्मनः उक्तम्। एवमेव राजनि सूर्यारोपस्य कारणं भवति कमलायाः संकोचे कमलानाम् असंकोचस्य आरोपः। अभिप्रायः वर्तते श्लिष्ट पदनिष्ठाः आरोपाः अत्र राजनि हंसादीनाम् आरोपाणाम् निमित्तानि सन्ति। अतः काव्य प्रकाश कृता लिख्यते एवं आरोपण निमित्तः वर्तते हंसादेः आरोपः। आरोपणानि विद्वन्मनः प्रभृतिषु उपमेयेषु मानस सरोवरादीनाम् आरोपणानि निमित्तानि यस्य तादृशः आरोपण निमित्तः हंसादेः आरोपः वर्तते। हंसादीनाम् आरोपस्य निमित्तानि विद्वन्मनः प्रभृतिषु मानस सरोवरादीनाम् आरोपणानि सन्ति। एवं अत्र
राजरूपः पदार्थः वर्णनीयः एक एव। तत्र हंसादीनां नानोपमानानाम् आरोपः कृतः, नानोपमानानाम् अभेदः ग्रथितः वर्तते। तो यथा सूत्रे नानामनयः ग्रथिताः भवन्ति तदा माला भवति। अतः इदं परंपर अत्र श्लिष्ट शब्द निबंधनम परंपरित रूपकम यत् वर्तते तन्माला रूपम वर्तते। माला रूपम श्लिष्ट परंपरितम रूपकम वर्तते, तत्रापि श्लिष्ट शब्द निबंधनम। अत्र एकः प्रश्नः काव्य प्रकाशकृता उत्थापितः। श्लिष्ट परंपरित रूपकम वस्तुतः न शब्दालंकारः नार्थालंकारः अपितु उभयालंकारः वर्तते। यत्र कानिचन पदानि पर्याय परिवृत्ति सहानी भवन्ति, कानिचन च पदानि पर्याय परिवृत्त्य सहानी भवन्ति, तत्र शब्दार्थालंकारः उभयालंकारः स्वीक्रियते। अत्र पद्ये विद्वन्मानस हंस इत्यत्र मानस शब्दस्य स्थाने तत्पर्यायभूतः कश्चन अन्यः शब्दः यदि प्रयुज्यते तदा अर्थद्वयस्य लाभः न भवति, रूपकम न सिद्ध्यति। यदि उच्यते विद्वत्स्वान्त मानस पदम अपाक्रियते तत्स्थाने तत् पर्यायः स्वान्त शब्दः मनः शब्दः दीयते तर्हि आरोपः न भवति। एवं मानस पदम वैरी कमला संकोच पदम दुर्गा मार्गण पदम समित पदम सत्य प्रीति पदम विजय पदम परिवृत्य सहम वर्तते। एतत् परिवर्तयितुं न शक्यते, अन्यथा रूपकस्य हानि भवति। किन्तु विद्वन् इति शब्दस्य स्थाने अन्यः विपश्चित सुधी प्रभृतयः शब्दाः यदि प्रयुज्यन्ते तदापि रूपकं तिष्ठति। विपश्चिन्मानस छन्दोभङ्गः भवति, किन्तु अत्र एतदेव बोधनीयं वर्तते यत् विद्वत् शब्दस्य स्थाने तत्पर्यायः यदि प्रयुज्यते तर्हि तदापि रूपकं तत्र तिष्ठति। वैरीपदम् इत्यस्य स्थाने शत्रुपदम् उच्यते तदापि
रूपकं भवति। शत्रुकमला इति कथनेपि रूपकं भवति। दीप्तद्युते इत्यस्थाने अन्यः अपि शब्दः प्रयोक्तुं शक्यते। एवं विद्वदादि पदं पर्याय परिवृत्ति सहं वर्तते, किंतु मानसादि पदं पर्याय परिवृत्ति सहं नास्ति। एवमिह केषुचित् शब्देषु पर्याय परिवृत्त्या सहत्वं वर्तते, केषुचित् शब्देषु पर्याय परिवृत्ति सहत्वम् अस्ति। मानसादिपदे पर्याय परिवृत्त्या सहत्वं वर्तते, अन्यत्र तु विद्वदादिपदे पर्याय परिवृत्ति सहत्वम् अस्ति। पर्याय परिवर्तनं विद्वदादि पदानि सहन्ते। तो एतादृश स्थले शब्दार्थालंकारः स्वीकरणीयः। अत्र तु काव्य प्रकाशे अर्थालंकारस्य प्रस्तावः वर्तते। अतः शब्दार्थालंकार भूतः श्लिष्ट परंपरित रूपकालंकारः अर्थालंकार प्रकरणे कथम लक्ष्यते इति प्रश्नः। एवं प्रश्नम् उत्थाप्य स्वयमेव उत्तरं दीयते कि प्रसिद्ध्यनुरोधात् अत्र तथा मया उक्तम्। प्राक्तनाः ये पूर्वाचार्याः भामहादयः ये सन्ति ते सर्वे श्लिष्ट परंपरितम् अर्थालंकार मध्ये लक्षयन्ति। अतः प्रसिद्ध्यनुरोधात् मया श्लिष्ट परंपरित रूपकम् अर्थालंकार मध्ये अलक्षि। वस्तुतस्तु मन्मते शब्दार्थालंकारोऽयं वर्तते इति उक्तम्। यद्यपि शब्दार्थालंकारोऽयम् इति उक्तम् मया पूर्वम् श्लेष निरूपण प्रकरणे प्रोक्तम्, पुनः अग्रे शंकरालंकार प्रसंगे वक्ष्यते च। तथापि प्रसिद्ध्यनुरोधात् अत्र अयं श्लिष्ट परंपरित रूपकालंकारः उक्तः। अन्ये केचन सन्ति ते तैः अयम् अलंकारः एक देश विवर्ती रूपकम् उच्यते। एकस्मिन् देशे विशेष रूपेण श्लेषवशात् वर्तमानत्वेन अन्यैः भामहादिभिः इति टीकायां लिख्यते एक देश विवर्ती रूपकम् अभिधीयते। एवं अत्र मतांतरम् अस्ति। जदस्तु किंतु श्लिष्ट परंपरित रूपकम् मम्मट मते शब्दार्थालंकारः, किंतु अर्थालंकार मध्ये प्राचामाचार्याणां रीतिमाश्रित्य अर्थालंकार मध्ये अयं लक्षितः। पूर्वम् उक्तं परंपरित रूपकं श्लिष्ट शब्द निबंधनं भवति। तत्र आरोप विषयस्य उपमेयस्य आरोप्यमाणस्य
उपमानस्य च वाचकः शब्दः यत्र एक एव भवति श्लिष्टः भवति तस्य उदाहरणं दत्तम्। किन्तु क्वचित् अश्लिष्ट पद निबंधनः परंपरित रूपकालंकारः भवति भेदभाजीवाचके यत्र आरोप विषयस्य उपमेयस्य वाचकं पदं भिन्नम् आरोप्यमानस्य उपमानस्य वाचकं च पदं भिन्नम् तत्रापि परंपरित रूपकं भवति। एतस्य उदाहरणम् अग्रे दत्तम् अस्ति। आलानं जयकुञ्जरस्य दृशदां सेतुः विपद्वारिधेः पूर्वाद्रिः करवालचण्डमहसः लीलोपधानं श्रियः संग्रामामृतसागरप्रमथन क्रीडाविधौ मन्दरः राजन् राजति वीरवैरिवनिता वैदभ्यदः ते भुजः। अत्रापि कस्यचिद् राज्ञः शौर्यस्य वर्णनं वर्तते। तर्हि उच्यते हे राजन् ते भुजः राजति तव भुजः बाहुः शोभते। स बाहुः कीदृशः वर्तते तर्हि उच्यते बाहुः तव आलानम् अस्ति। आलान शब्दस्य अर्थः गजबन्धनस्तम्भः। स विशालः स्तम्भः यत्र गजः बद्धुं शक्यते। तव भुजः आलाना भिन्नः वर्तते निगडा भिन्नः वर्तते। यदि तव भुजः निगडः वर्तते तर्हि निगडे गजः बध्यते। तव भुजे किं बध्यते तबुच्यते जयकुञ्जरस्य आलानम्। जयः जः वर्तते विजयः पराभवः वर्तते स एव अस्ति कुञ्जरः गजः। तो विजय रूपस्य गजस्य आलानं वर्तते तव भुजः। यथा आलाने बन्धनस्तम्भे गजः बध्यते। गजः तं बन्धनस्तम्भम् उच्छेतुं न प्रभवति सदैव संबद्धः भवति। तथैव विजयः यः वर्तते तव भुजेन नित्यः संबद्धः। तव भुजात् कदाचनापि विजयः उच्छिन्नः न भवति। तो जय रूपः यः कुञ्जरः तस्य आलानम् अस्ति। एवं विपद बारिधेः विपदेव बारिधिः समुद्रः दुस्तरत्वात् यथा समुद्रः दुस्तरः
अगाधः गभीरश्च तथैव दुस्तरा अगाधा गभीरा या विपत् वर्तते तर्हि विपद एव वारिधिः तस्य सेतुः अस्ति। तव भुजः विपत्तिरूपस्य समुद्रस्य सेतुः वर्तते। तत्रापि किं काष्ठस्य सेतुः? काष्ठस्य सेतुस्तु भङ्गुरः भवति, अतः नहि उच्यते दृशदाम्। दृशच्छब्दः प्रस्तरस्य बोधकः, तर्हि दृशदाम् सेतुः अस्ति। शिलामयः तरणमार्गः वर्तते। अतीव सबलः ससारः सेतुः अस्ति, अर्थात तव भुजम् आश्रित्य विपत्वारिधिः तरतुं शक्यते। विपत्वारिधेः पारं गन्तुं शक्यते। यथा दृशत्सेतौ वारिध्युत्तारण समुद्रोत्तारण सामर्थ्यं भवति, तथा तव भुजे वर्तते। एवं पूर्वाद्रिः वर्तते। पूर्वः अद्रिः पूर्वाचलः उदयाचलः वर्तते तव भुजः। कस्य? तत्करवालचण्डमहसः। करवालः यः वर्तते खड्गः, स एव अस्ति चण्डमहाः। चण्डं भवति अतीव तीक्ष्णं भवति। महः तेजः यस्य स चण्डमहाः सूर्यः वर्तते। एवं तव भुजः खड्गरूपस्य सूर्यस्य पूर्वाचलः। यथा पूर्वाचलः उदयाचलः सूर्योदयस्य स्थानं, तथा खड्गोदयस्य स्थानं। यथा प्रभातकाले सूर्यस्य पूर्वाचलेन नित्यः एव सम्बन्धः भवति, तथैव तव भुजेन नित्यः एव खड्गस्य सम्बन्धः। और लीलोपधानं श्रियः। तव भुजः लीलोपधानं सुख सुखोपधानम् उपबर्हम् तकिया इति उच्यते। लक्ष्म्याः सुखस्वापस्य उपधानं वर्तते तव भुजः। तव भुजे लक्ष्मीः स्वशिरः निधाय सुखेन स्वपिति। लीलोपधाना भिन्नः तव भुजः। एवं तव भुजः मंदरः वर्तते। मंदराचलः। कः मंदराचलः? तत्संग्रामामृत सागर प्रमथन क्रीडा विधौ। संग्रामः एव वर्तते अमृत सागरः। यथा
अमृत सागरात् चतुर्दश रत्नानि अनेकानि रत्नानि प्रादुर्भूतानि तथा संग्रामात् विजयेन त्वया नाना रत्नानि शत्रूणां नाना रत्नानि गजास्वादीनि गृह्यन्ते। अतः संग्रामः एव वर्तते अमृतसागरः। तस्य यत् प्रमथनं वर्तते प्रमथने तत्र क्लेशः नास्ति। प्रमथन रूपाया वर्तते क्रीडा। प्रमथन रूपाया क्रीडा वर्तते। तस्याः क्रीडायाः विधौ मंदराचलः तव भुजः अस्ति। एवं वीरवनिता वैधव्यतः वीराणां याः वनिताः सन्ति न तु कातराणां भीरूणां तासां वनितानां वैधव्यतः वर्तते। वैधव्यकरः वर्तते अर्थात शत्रवः त्वया व्यापाद्यन्ते तईदृशः तव भुजः। अत्र राज्यः भुजः एकः। अत्र अनेकेषाम् उपमानानाम् आरोपः। आलानस्य दृशत्सेतोः पूर्वाद्रेः लीलोपधानस्य मंदराचलस्य च अभेदः भुजरूपे उपमेये आरोपितः। भुजः एकः सूत्रस्थानीयः। तत्र आलानादीनि उपमानानि अत्र मणिस्थानीयानि सन्ति। एवं अत्रापि मालारूपं रूपकं वर्तते परंपरित रूपकं। तत्र उपमेयस्य उपमानस्य च अत्र पृथक् पदाभ्याम् उपस्थितिः। यथा भुज इति उपमेयस्य भुजपदेन, आलानमिति पदस्य आलानमिति शब्देन, गजरूपस्य उपमानस्य कुंजर शब्देन, एवं सेतु शब्देन। तो उपमानवाचकाः अत्र शब्दाः श्लिष्टाः न सन्ति। भिन्नैः भिन्नैः शब्दैः येषाम् उपस्थितिः वर्तते। अतएव उक्तम् अत्र जयादेः भिन्न शब्दवाच्यस्य। जयादयः ये पदार्थाः ते भिन्न शब्दवाच्याः सन्ति। तो कुंजरत्वाद्यारोपे भुजस्य आलानत्वाद्यारोपो अत्र युज्यते। यदि राजनी निगडत्वम् आलानत्वम् आरोपितं तर्हि राजसंबंधिनः कस्यचित् पदार्थस्य कुंजरत्वम् आरोपनीयम्। अथवा राजसंबंधिनः जयस्य यदि कुंजराभेदः वर्णितः, जये कुंजरत्वम् आरोपितं तर्हि जयः संबद्धः वर्तते भुजेन
अतः भुजे आलानत्वम् आरोपनीयम्। एवं अत्र आरोपस्य निमित्तत्वेन आरोपांतरं प्रति निमित्तत्वेन श्लिष्ट परंपरित रूपकं अश्लिष्ट शब्द निबंधनम परंपरित रूपकं वर्तते, तत्रापि मालारूपम्। एवं परंपरित रूपकस्य द्वौ भेदौ, श्लिष्ट परंपरितम अश्लिष्ट परंपरितम च। तत्रापि श्लिष्ट परंपरितस्य अश्लिष्ट परंपरितस्य च मालारूपः भेदः एवं अमालारूपः भेदः अपि भवति। तत् स भेदः अग्रिमे दिने विचारयिष्यते। अद्य समयः जातः। अद्य एतावदेव।